श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रविद्यो लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेः पीत्वान्न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः। तस्मात्त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। द्रोणैः च भीष्मैः च जयद्रथैः च कर्णं तथान्यानपि योधवीरान् मया हतांस्तैः यहि मा व्यतिष्ठा यद्यस्य जेतासि रणे सवदनान्। संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय इवाह कृष्णं सगद्गदं भीतभीतप्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्रहिष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्सन्ति च सिद्धसङ्घाः। कस्माच्च तेन न मेरन्महात्मन् गरीयसे भ्रमणप्यधिकर्त्रे अनन्तदेवेश जगन्निवास तमक्षरं सदसत्तत्परं यत्। त्वमादिदेवः पुरुषः पुराणस्तमस्य विश्वस्य परन्निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततो विश्वमनन्तरूप। वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहस्य नमो नमस्तेऽस्तु सहस्रकृत्या पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्तं सर्वं समाप्नोषि ततोऽसि सर्वः। सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन व्यापि। जच्चावः सर्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकथवाप्यच्युत तत्समक्षं तत्क्षामये तामहम् अप्रमेयम्। पितासि लोकस्य चराचरस्य तमस्य पूज्यस्य गुरुर्गरीयन् न तत्समोऽस्त्यभ्यधिकः कुतन्य लोकत्रयीप्यप्रतिमप्रभावम्। तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये तामहमीशमीड्यम्। पितेव पुत्रस्य सखेव सख्युः प्रियप्रियायार्हसि सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात्
तेजमयं विश्वमनन्तमाद्यै जन्मे त्वदन्येन न दृष्टपूर्वम् अमेधयज्ञाद्धैर्नेन दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यम् अहं निर्लोके द्रष्टुं त्वदन्येन कुरु प्रवीर मातिव्यथा मा च विमूढभावो दृष्टारूपं गुरो मे दृङ्ममेदं व्यपितभिप्रीतमनः पुनस्तं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनो वासुदेवस्त्वथुक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सम्मो वपुर्महात्मा अर्जुन उवाच दृष्टेदं मनुष्यं रूपं तव सौम्ये जनार्दन इदानीमस्मि संवृत्य सचेतप्रकृतिं गतः श्रीभगवानुवाच सुदर्शमिदं रूपं दृष्टवानसि मम देवयप्यस्य रूपस्य नित्यं दर्शनाकाङ्क्षिणः नाहं विदैर्न तपसा न दानेन न च जया शक्य एवंविधः द्रष्टुं दृष्टवानसि मयि यथा भक्त्या तनन्यया शक्य अहमेव विधर्जुन ज्ञातुं द्रष्टुं च तत्तेन प्रविष्टुं च परन्तप मत्कर्म कृत् मत्परो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डव। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।